परब्रह्म कृष्ण इति अभिधीयते तन्निर्वचनाच्च यद्यपि सदैव कृष्ण तथापि पाकृतत्वात् अथवा आश्रयेषु स्वस्वरूपात्मकस्य सत्प्रकटनात् तादस्यापि स्वरूपानन्दम् अहं ददानादि इदानीमेव कृष्णत्वं प्रकृतवान् इत्यर्थः। एतत् गोपनाय शब्दच्छलेन वर्णाक्रमम् उक्तवान्। तेषां नाम संकर्षण रूपो युक्त लोकानुगुणत्वात् पुरुषोत्तम रूपो युक्त सर्वसमन्वयात् नामान्तरमप्यः प्राग्रयमिति। काचित् देश विशेषे प्राक् अतः गृहात् गमनात् पूर्वमेव वसुदेवस्य पुत्रो जात। वसुदेवस्येति तवेति च समानाधिकरणाय आदिदैविकस्य वसुदेवस्य तव आत्मजो जात इति उक्तम्। भवन्त अनेक पद्यम्नता उक्त्वा वसुदेवे शुद्धात्वे आविर्भावात् अनिरुद्धाच्च वस्तुतस्तु अस्वाम् आत्मज कचित् वसुदेवस्य जादिति तस्य बुद्धिः। वसुदेवायात्वे हेतु सीमानिति लक्ष्मीपतिरयम् इत्यर्थः। एवं गूढ़ अभिप्रायम् अभिज्ञाय एतद् जातरम् अभिप्रेत स्वरूपे जानाति यावन् यदा अस्मिन् यादसीति अतएव सम्यक् केन प्रकारेण च वक्ष्यते। एवं नामद्वयम् उक्त्वा गुणं गायनम् अनन्तस्येति च सर्वशास्त्रेषु तानि नामानि स्वतएव ज्ञातव्यानि इत्यादि दिशति। बहूनीति बहूनि संख्यतानि नामानि रूपाणि च अन्यानि च क्रियाणां निवृत्तायां तदनामान्यस्य व्याचक पाठकवद्रूपं तादृशी भिन्नं भवति। तदा कच्चित् गुणयोगात् तत्प्रवृत्तिरूपेण आवश्यकत्वात् गवादिव सर्वथा भवति। चकरान् नामरूपयो क्रियायां नित्यत्वं प्रतिपादयन्ति सन्ति तेन भगवान् गोवर्धनम् उद्धरणम् सर्वदा वर्तयति गोवर्धनोद्धरणाधीरः। क्रियानामाभ्यां सहित गोवर्धनोद्धरणरूपा सर्वदा वर्तते। आद्यो अपि प्रतिकृत्यानुभावं भक्तानाम् अतो अनन्तानि रूपाणि नामानि च अस्तु वा कृष्णस्य भगवतः तदा सूतस्य इति अन्यथा तस्य भ्रमो भवेत्। वसुदेवस्य विद्यमानत्वात् न वाक्यबाधितार्थम् न स्तुत्यार्थम् अननुरूपाण्यपि भवन्ति इति व्यावृत्त्यर्थम्। गुणकर्मानुरूपाणि इति गुणानाम् औदर्यादीनां कर्मणां कालयदमनादीनां लौकिकानां नामानि अतः लौकिकानि भवन्ति इति गुणकर्मानुरूपाणि नामानि च लौकिकत्वेन अहम् एव वेदनो जनाः व्यवहरन्तम् उच्चारयन्ति च तथापि विचारभावात् न जानन्ति। अतो जना जननादि भाव धर्मयुक्ता क्लिष्टा इत्यर्थः। विचारस्थ क्रियायाम् अनित्यतायां रूपे एव कालादि परिणामाय प्रतिक्षणम् अन्यभावेन तत्समयेन प्राप्तं नाम अन्यदा अन्य अस्मिन् सम्बन्धरहितत्वात् वाचकानामेव न भवेत्। अतो निरर्थकानि नामानि न फलन्ति नार्थं करणं शोधयन्ति। अतः सर्वज्ञानेन केवलम् उच्चारितानि रूपसम्बन्धभावान् स्वतः अथ लौकिकत्वाज्ञानात् अग्निम् उच्चारणेन दाहभावात् भगवन्नामोच्चारणमपि न प्रपञ्च निवृत्ति। नामानि च वर्णात्मकम् एव जातानि पुरुषं जगत् नाममयम् इति उच्चारयितुम् अग्रे वक्ष्यतया स्थापयन्ति। नामानि विरूपवत् नाम रूपस्यापि भगवतो रूपाणि अतः भगवद्रूपां पाकतुल्यं पतीयते। ग्राहकदोषदेवं नामान्यपि लौकिकानां ग्राहकदोषादेव लौकिकवर्णयुक्तानि पतीयन्ते। वस्तुतस्तु अखण्डन् एव तथा ज्ञानपूर्वकं शुद्धभावेन वस्तु अवस्थाते खण्डायेन वा तथा ज्ञानपूर्वकं ज्ञात तद् बुद्ध्वा उच्चारितानि ननु लोकसिद्धानुवादकरूपाणि नामानि सर्वपुरुषार्थानि फलन्ति नान्यत् इति सिद्धान्तः।
अतो लोकन्यायेन उच्चारितानि फलाभावे दोषे संबंधवा न कापि अनुपपत्तिः। एतस्यैव तारतम्येन चित्तशुद्धि अतिशयो नामान्य भवन्ति। अन्यथा वृत्तस्य आदिदैविक सहितमेवेति कदाचित् पुलति। यथा आदिदैविको बोधपर्यन्तम् आवर्तते कालादीनां तु नामान्यमः आत्मज्ञानात् उच्चारयितुं परित्याग अनुगुणत्वात् सारूपेण साधकमिति लौकिकस्यापि प्रवर्तनात् परत्वेन मोक्षधातुत्वमिति अजामिला उपाख्यानस्यापि न आवेशातम्। अन्यथा ततः एव वैकुण्ठगमनं स्यात्। अतः उपायपरत्वम् एव लौकिकस्य तस्य तस्मादुक्तम् तानहं वेदनो जनायति। अनेन अनन्तानेव नामानि उक्तानि उपासरूपाणि च अनन्तकरणशोधकानि। तदवस्थां भगवद्रूपस्य स्मृतत्वात् नाम ग्राह्यमिति। अन्यथा नाम प्रसंगे रूपकथनं नाम व्यर्थं स्यात् ज्योतिषशास्त्र अभिज्ञत्वात्। रूपनाम ज्ञानार्थं भगवतो गुण कर्माण्यः एष एव इति। एष भगवान् परिदर्श्यमान व युष्मान् श्रिय आदास्यत। धृतवान् पोषितवान् पुतना